ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता श्रीमद् भगवद गीता अथो प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः। मामकाः पाण्डवश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यतां पाण्डुपुत्राणाम् आचार्यमहतीं च व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अथ्रोऽशुरामहेश्वासाः भीमार्जुन समायुधे ययोधानाभिराटश्च द्रुपदश्च महारथः। द्रुपदश्च महारथः। अत्रो शूरामहेश्वासाः अत्रो शूरामहेश्वासाः भीमार्जुन समायुधे ययोधानाभिराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्च कीतानः दृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् कुलधिक्कुन्तिभोजश्च शुभ्यश्च नरपुङ्गवाः सर्व्यश्च नरपुङ्गवाः। ॐ तत्सते इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे अर्जुन विषाद योग नाम प्रथमोऽध्यायः। हरिः ओम्। ओम श्री गुरुवे नमः। हरिः